मातः समस्त जगताम् मधुकैटभारेः सव्येतराक्षि परितोषिणि पद्मिनीड्ये नाथानुबद्ध भुवनावनबद्ध दीक्षे प्रत्यक्ष दैवतरमे तव सुप्रभातम्। छायेऽखिलाश्रितवरप्रदकल्पकल्पे विश्वाप्तधामनिलयामलदिव्यभासे आयाहि शीघ्रमघनाशिनि संश्रितानाम् श्रीसूर्यदैवतरमे तव सुप्रभातम्। प्रेम्णा परम्पति पुरस्कृतिमश्नुवाने नव्याब्जरागसहजन्म मनोज्ञकाञ्च्या शोभाम् विधायिनि उषे गगने पृथिव्याम् प्रत्यक्षदैवतरमे तव सुप्रभातम्। कृष्णाग्रजेन जगति परिरक्षणार्थम् संस्थापितोऽत्र दिशि षद्गणसेव्यदेशे छायाब्जनीश सहचर्युषयासनाथ श्रीहर्षवल्यधिपते तव सुप्रभातम्। इन्द्रादिनित्यनवराः सहितावरोधाः सन्तानपुष्पविलसत्करसम्पुटास्ते त्वद्दर्शनोत्सवकुतूहलचेतसश्च श्रीसूर्यदैवत विभो तव सुप्रभातम्। तारम् विरौति गृहकुक्कुटमण्डलीयम् पारावताः कलरवम् कलयन्ति पाल्याम् केळीषु कामलयमारुतमालपन्ति प्रत्यक्षदैवत विभो तव सुप्रभातम्। उत्फुल्लचम्पककुशेशयपाटलानाम् गन्धादिवाससुरभिः शिशिरो मृदुश्च त्वाम् सेवते मरुददृश्य वपुर्महात्मन् श्रीसूर्यदैवत विभो तव सुप्रभातम्। स्वामिन्नदभ्रवृजिनापह पुष्करिण्याम् स्नाताः प्रबोधमनसः श्रुतिवर्त्मनिष्ठाः गायन्ति साममधुरम् ऋषितुल्यविप्राः श्रीहर्षवल्यधिपते तव सुप्रभातम्। रम्याग्रहर्म्यविततौ कलभाषिणीनाम् वीणानिनादकलितामृतभव्यगानम् संश्रूयते भवदनन्तगुणानुबन्धी श्रीसूर्यदैवत विभो तव सुप्रभातम्। गोपाङ्गनादधिविमन्थनमञ्जुघोषाः सद्ब्रह्मचारिमुखनिर्गतमन्त्रपाठः प्राबोधिकीमपि करोति तवाद्य सेवाम् प्रत्यक्षदैवत विभो तव सुप्रभातम्। प्रत्योषरागसुमनोहर पुष्करिण्याम् किञ्चिद्विकासिकमलोद्गतभृङ्गराजिः भीतान्धकारकनिकेव हठात् प्रयाति श्रीहर्षव।